श्री गणेशाय नमः। अमरकोशः प्रथमं काण्डं 1। यस्य ज्ञानदया सिन्धोः अगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च। समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैः नामलिङ्गानुशासनम्। प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुंसकज्ञेयं तद्विशेषविदेः क्वचित्। भेदाख्यानाय न द्वन्द्वः नैकशेषो न संकरः कुत्रोऽत्र भिन्नलिङ्गानाम् अनुक्तानां क्रमादृते। त्रिलिङ्ग्यां त्रिष्विति पदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं द्वन्द्वार्थादिन पूर्वभाक्।